वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्ति संवर्धिनी। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम्। मघापुरुषस्य विज्ञोराद्य प्रवर्धमानद्य आद्य ब्रह्मणः सुदीपराद्ये श्री श्वेतभराकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतपर्वते भरतखण्डे शकाब्दे मेरोगो दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यापकार्ये प्रभारी षष्टि संवत्सराणां वत्से सोमकृतनाम संवत्सरे दक्षिणायने कार्तीकमासे शुक्लपक्षे तृतीयायां सुपतितौ वासरगा वासरस्तु गुरुवासरुद्रायां मूलानक्षत्रेरुद्रायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण सकलविशेषणवैष्टायाम् अस्यां शोभादिदौ యజమానస్య గోత్రోద్భవస్య. అందరూ మీ గోత్రం పేరు మనసులో మరించుకోండి, వాళ్ళు వాళ్ళ గోత్రం పేరు మనసులో చెప్పుకోండి. యజమానస్య క్షేమస్థైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం శ్రీ పద్మావత్యాః పరిపూర్ణ కృపాకటాక్షసిద్ధ్యర్థం శ్రీ పద్మావతి దివ్యశ్రీ చరణారవిందయోగో ఆచార్యముఖేన కళ్యాణోత్సవమహం కరిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. వాద్యం. ఓం శ్రీ పద్మావతీ దేవ్యై నమః. త్రైలోక్యపూజితే దేవి కమలే విష్ణువల్లభే యదా త్వమచలా కృష్ణే తదా భవమయి స్థితా. ఈశ్వరీ కమలే దేవి శరణం చ భవానఘే. తిరుచానూరు దివ్యక్షేత్రము నుండి ఈ మార్గశీర్షమాసం లక్ష్మీవారము నాడు సాక్షాత్తు శ్రీ మహాలక్ష్మీ స్వరూపమైన శ్రీ మహాలక్ష్మిగా భక్తుల చేత కీర్తింపబడుతున్నటువంటి ఆ శ్రీ మహాలక్ష్మి అమ్మవారికి శ్రీనివాస పరమాత్మకు జరుగుతున్నటువంటి ఈ తిరుకళ్యాణ మహోత్సవం పాంచరాత్ర ఆగమంగా కైంకర్యపరులు అక్కడ విశేషమైనటువంటి క్రతువుని నిర్వర్తిస్తున్నారు. ప్రప్రథమంగా భక్త సంకల్పాన్ని ఆ తల్లికి మనవి చేసి స్వతంత్ర లక్ష్మిగా ఉన్నటువంటి ఆ శ్రీ మహాలక్ష్మికి జరుగుతున్నటువంటి కళ్యాణ మహోత్సవంలో విశ్వక్సేన ఆరాధన తదుపరి శుద్ధి పుణ్యాహవాచన కార్యక్రమాన్ని కైంకర్యపరులు నిర్వర్తిస్తున్నారు. పద్మముల వంటి నేత్రములతో పద్మహస్తయై పద్మదళాయదాత్రి అయి పద్మముఖిగా పద్మోద్భవగా పద్మసరోవర క్షేత్రం నుంచి ఆ తల్లి మనకి దర్శన భాగ్యాన్ని అనుగ్రహిస్తోంది ఈ మార్గశీర్ష లక్ష్మీవారన్నాడు. ఎవరైతే ఈ మార్గశిర మాసంలో బృహస్పతి వాసరం అంటే గురువారం నాడు శ్రీ మహాలక్ష్మి అమ్మవారిని భక్తితో ధ్యానిస్తారో ఆ తల్లి యొక్క సమస్తమైన అనుగ్రహాన్ని పొందగలుగుతారు. సుఖమైనటువంటి దాంపత్యం పొందాలన్నా, కన్యలకు శీఘ్రమే మంచి వరుడితో వివాహం కావాలి అన్నా, సమస్త సంపదలు రుణబాధలు తొలగాలన్నా మార్గశిర మాసంలో వచ్చేటువంటి గురువారం నాడు ఎవరైతే సభక్తితో ఆ తల్లిని వేడుకుంటారో, పూజిస్తారో, అర్చిస్తారో, కీర్తిస్తారో, జపిస్తారో వారు తరిస్తారు. అటువంటి ఈ రోజున ఆ తల్లి కళ్యాణోత్సవాన్ని ఆ శ్రీ వెంకటేశ్వర స్వామివారితో మనం చూడడం అన్నది ఆ అదృష్టాన్ని మనం కొనియాడడం మన తరం కాదు. కన్నుల నిండుగా కరుణామూర్తి అయి కమనీయ కళ్యాణ సామ్రాజ్ఞిగా అపారదయా సాంద్రగా ఆద్యంతములలో నిండి నిబిడీకృతమైన మాతృత్వానికి ప్రతీకగా అమ్మగా ఆ అలమేలు మంగమ్మ అపార భక్త వాత్సల్యంతో సమస్త కోర్కెలను తీర్చేటువంటి భువనైక మాతగా ఆ తల్లి సాక్షాత్కరించింది. అదిగో అక్కడ కలశారాధన కైంకర్యపరులు పాంచరాత్ర ఆగమంగా నిర్వర్తిస్తూ ఉన్నారు. అంటే ప్రప్రథమంగా అమ్మవారి యొక్క కళ్యాణోత్సవ క్రతువులో జరిగేటువంటి విశేషంగా కలశస్థాపన చేసి అష్టదళ పద్మాన్ని లిఖించి, పద్మావతీదేవికి ప్రియమైనది పద్మము కాబట్టి దాన్ని లిఖిస్తారు. ఆ తదుపరి కలశస్థాపన, కలశారాధన, విశ్వక్సేనుల వారి ఆరాధన, శుద్ధి పుణ్యాహవాచన కార్యక్రమాన్ని జరిపించి ఆ తర్వాత కంకణ పూజ నిర్వర్తిస్తారు. భక్తితో వీక్షిద్దాం. పవిత్ర అగ్నే వితతమంతర బ్రహ్మతేన పుణీమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పుణీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యై భక్తిస్తనువో వీతపృష్ఠాః తయా మదంతః సధమాద్యేషు వయగ్స్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాతః ప్రాణేనే శిరోమయో భూః యావా పృథివీ పయసా పయోభిः ఋతావరీ యజ్ఞియే మా పునీతాం బృహద్భిः సమితస్త్రిభిः వరిశిష్ఠైర్దేవమన్మభిः అగ్నే దక్షైः పునాహిమా येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतकं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति शांति शांति। आदित्यं चरुन्नर्पपेत् सङ्ग्राममुपप्रयास्यन्नियं वा अदितिरस्यामेव पूर्वे प्रतितिष्ठन्ति वैश्वानरं द्वादशकपालं निर्पपेदायतनं गत्वा संवत्सरो वा अग्निर्वैश्वानरः संवत्सरः खलु वै देवानामायतनमेतस्माद्वा आयतनात् देवा असुरानजयन यद्वैश्वानरं द्वादशकपालं निर्पपति देवानामेवायतने यतते जयति तगं संग्रामम् एतस्मिन् वा एतौ मृजाते यो विद्विषाणयोरन्नमत्ति वैश्वानरं द्वादशकपालं निर्पपेद्विद्विषाणयोरन्नं जग्ध्वा। संवत्सरो वा अग्निर्वै ईश्वानरः संवत्सरस्वदितमेवात्तिनास्मिन् मृजाते संवत्सराय वा एतौ सममाते यौ सममाते तयोर्यः पूर्वोऽभिदृश्यति तं वरुणो गृह्णाति वैश्वानरं द्वादशकपालं निर्वपेत् सममानयोः पूर्वोऽभिदृश्य संवत्सरो वा अग्निर्वै ईश्वानरः संवत्सरमेवाप्त्वानिर्वरुणं परस्तादभिदृश्यति नैनं वरुणो गृह्णात्याव्यं वा एष प्रतिगृह्णाति यो विं प्रतिगृह्णाति वैश्वानरं द्वादशकपालं निर्वपेदविं प्रतिगृह्य संवत्सरो वा अग्निर्वै ईश्वानरः संवत्सरस्वदितामेव प्रतिगृह्णाति नाव्यं प्रतिगृह्णात्यात्मनो वा एष मात्रामाप्नोति य उभयादत् प्रतिगृह्णात्यश्वं वा पुरुषं वा वैश्वानरं द्वादशकपालं निर्वपेदुभयादत् प्रतिगृह्य संवत्सरो वा अग्निर्वै ईश्वानरः संवत्सरस्वदितमेव प्रतिगृह्णाति नात्मनो मात्रामाप्नोति वैश्वानरं द्वादशकपालं निर्वपेत् सनिमेष्यन् संवत्सरो वा अग्निः वैश्वानरो यदा खलु वै संवत्सरं जनतायाञ्चरति अथ सधनार्घो भवति यद्वै ईश्वानरं द्वादशकपालं निर्वपति संवत्सरसातामेव सनिमभिप्रच्यवते दानकामा अस्मै प्रजा भवन्ति यो वै संवत्सरं प्रयुज्य न विमुञ्चत्य प्रतिष्ठानो वै स भवति एतमेव वै ईश्वानरं पुनरागत्य निर्वपेद्यमेव प्रयुङ्क्ते तं भागधेयेन विमुञ्चति प्रतिष्ठित्यै यया रज्ज्वोत्तमान् गामाजेत्तां भ्रातृव्याय प्रहिणुयान्निर्ऋतिमेवास्मै प्रहिणोति। ऐन्द्रं चरुन्नत्पपेत् पशुकाम ऐन्द्रा वै पशव इन्द्रमेव स्वेन भागधेयेनोपधावति स एवास्मै पशून् प्रयच्छति पशुमानेव भवति चरुद्भवति स्वादेवास्मै योनेः पशून् प्रजनयतीन्द्रायेन्द्रियावते पुरोडाशमेकादशकपालं निर्वपेत् पशुकाम इन्द्रियं वै पशव इन्द्रमेवेन्द्रियावन्तम् स्वेन भागधेयेनोपधावति स एवास्मा इन्द्रियं पशून् प्रयच्छति पशुमानेव भवतीन्द्राय घर्मवते पुरोडाशमेकादशकपालं निर्वपेत् ब्रह्मवर्चसकामो ब्रह्मवर्चसं वै घर्म इन्द्रमेव घर्मवन्तग्स्वेन भागधेयेनोपधावति स एवास्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चस्येव भवतीन्द्रायार्कवते पुरोडाशमेकादशकपालं निर्वपेदन्नकामोऽर्को वै देवानामन्नमिन्द्रमेवार्कवन्तग्स्वेन भागधेयेन उपधावति स एवास्मा अन्नं प्रयच्छत्यन्नाद एव भवतीन्द्राय घर्मवते पुरोडाशमेकादशकपालं निर्वपेदिन्द्रायेन्द्रियावत इन्द्रायार्कवते भूतिकामो यदिन्द्राय घर्मवते निर्वपति शिर एवास्य तेन करोति यदिन्द्रायेन्द्रियावत आत्मानमेवास्य तेन करोति यदिन्द्रायार्कवते भूत एवान्नाद्ये प्रतितिष्ठति भवत्येवेन्द्रायागं होमुचे पुरोडाशम् एकादशकपालं निर्वपेद्यः पाप्मना गृहीतः स्यात् पाप्मा वा अगंह इन्द्रमेवागं होमुचम् स्वेन भागधेयेनोपधावति स एवैनं पाप्मनो गुंहसो मुञ्चतीन्द्राय वै मृधाय पुरोडाशमेकादशकपालं निर्वपेद्यमृधोऽभिप्रवेपेरन् राष्ट्राणि वाभिसमयुरिन्द्रमेव वै मृधम् स्वेन भागधेयेनोपधावति स एवास्मान् मृधोपहन्तीन्द्राय त्रात्रे पुरोडाशमेकादशकपालं निर्वपेत् बद्धो वा परियत्तो वेन्द्रमेव त्रातारग्स्वेन भागधेयेनोपधावति स एवैनं त्रायत इन्द्रायार्काश्वमेधवते पुरोडाशमेकादशकपालं निर्वपेद्यं महायज्ञो नोपनमेदेते वै महायज्ञस्यान्त्ये तनूजदर्काश्वमेधाविन्द्रमेवार्काश्वमेधवन्तम् स्वेन भागधेयेनोपधावति स एवास्मा अन्ततो महायज्ञं च्यावयत्युपैनं महायज्ञो नमति। इन्द्रायान्वृजवे पुरोडाशमेकादशकपालं निर्वपेद्ग्रामकाम इन्द्रमेवान्वृजुग्स्वेन भागधेयेनोपधावति। स एवास्मै स जाताननुकान् करोति ग्राम्येव भवतीन्द्राण्ये चरुन्नत्वपेद्यस्य सेना सगुंशिते वस्यादिन्द्राणी वै सेनायै देवतेन्द्राणीमेव स्वेन भागधेयेनोपधावति सैवास्य सेनागुं सग्युष्यति बल्बजानपीध्मे सन्नह्येद्गौर्यत्राधिष्कन्नान्यमेहत्ततः बल्बजा उदतिष्ठन् गवामेवैनन्यायमपि नीयगावेदयतीन्द्राय मन्युमते मनस्वते पुरोडाशमेकादशकपालं निर्वपेत् सङ्ग्रामे संयत्त इन्द्रियेण वै मन्युना मनसा सङ्ग्रामं जयतीन्द्रमेव मन्युमन्तं मनस्वन्तज्ञस्वेन भागधेयेनोपधावति स एव स्मिन्निन्द्रियं मन्युं मनो दधाति जयति तगं सङ्ग्राममेतामेव निर्वपेद्यो हतमना स्वयं पाप इव स्यादेतानि हि वा एतस्मादपक्रान्तानि अथैष हतमना स्वयं पाप इन्द्रमेव मन्युमन्तं मनस्वन्तज्ञस्वेन भागधेयेनोपधावति स एवास्मिन्निन्द्रियं मन्युं मनो दधाति न हतमना स्वयं पापो भवतीन्द्राय दात्रे पुरोडाशमेकादशकपालं निर्वपेद्यः कामयेत दानकामा मे प्रजास्युरितीन्द्रमेव दातारग्स्वेन भागधेयेनोपधावति स एवास्मै दानकामाः प्रजाः करोति दानकामा अस्मै प्रजा भवन्ति इन्द्राय प्रदात्रे पुरोडाशमेकादशकपालं निर्वपेद्यस्मै प्रत्नमिव सन्न प्रदीयेतेन्द्रमेव प्रदातारम् स्वेन भागधेयेनोपधावति स एवास्मै प्रदापयतीन्द्राय सुत्राम्णे पुरोडाशमेकादशकपालं निर्वपेदपरुद्धो वापरुध्यमानो वेन्द्रमेव सुत्रामानग्स्वेन भागधेयेनोपधावति स एवैनन्त्रायतेन परुध्यो भवतीन्द्रो वै सदृं देवताभिरासीत् स न व्यावृतमगच्छत् स प्रजापतिमुपाधावत्तस्मा एतमैन्द्रमेकादशकपालं निरवपत्तेनैवास्मिन्निन्द्रियमदधाच्छक्वरीयाज्यानुवाक्ये अकरोत् वज्रो वै शक्वरी स एनं वज्रो भूत्या ऐन्ध सोऽभवत्सो बिभेद्भूतः प्रमाधक्ष्यतीति स प्रजापतिं पुनरुपाधावत् स प्रजापतिः शक्वर्या अधिरेवतीन्निरमिमीत शान्त्या अप्रदाहाय यो लग्श्रिये सन्सदृङ् स्यात् तस्मा एतमैन्द्रमेकादशकपालं निर्वपेदिन्द्रमेव स्वेन भागधेयेनोपधावति स एवास्मिन्निन्द्रियं दधाति रेवती पुरोनुवाक्या भवति शान्त्या अप्रदाहाय शक्वरीयाज्या वज्रो वै शक्वरी स एनं वज्रो भूत्या इन्धे भवत्येव आज्ञा वैष्णवमेकादशकपालं निर्वपेदभिचरन् सरस्वत्याज्यभागा स्यात् बार्हस्पत्यश्चरुर्यदा आज्ञा वैष्णव एकादशकपालो भवत्यग्निः सर्वा देवता विष्णुर्यज्ञः देवताभिश्चैवैनं यज्ञेन चाभिचरति सरस्वत्याज्यभागा भवति वाग्वै सरस्वती वाचैवैनमभिचरति बार्हस्पत्यश्चरुर्भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवैनमभिचरति प्रति वै परस्तादभिचरन्तमभिचरन्ति द्वे द्वे पुरोणुवाक्ये कुर्यादति प्रयुक्त्या एतयैव यजेताभिचर्यमाणः देवताभिरेव देवताः प्रतिचरति यज्ञेन यज्ञं वाचा वाचं ब्रह्मणा ब्रह्म स देवताश्चैव यज्ञं च मध्यतो व्यवसर्पति तस्य न कुतश्चनोपाव्याधो भवति नैनमभिचरन् स्तृणुते आज्ञा वैष्णवमेकादशकपालं निर्वपेद्यं यज्ञो नोपनमेदग्निः सर्वा देवताः विष्णुर्यज्ञोऽग्निं चैव विष्णुं च स्वेन भागधेयेनोपधावति तावेवास्मै यज्ञं प्रयच्छत उपैनं यज्ञो नमत्याज्ञा वैष्णवं घृते चरुन्निर्वपेच्चक्षुष्कामोऽग्नेर्वै चक्षुषा मनुष्या विपश्यन्ति यज्ञस्य देवा अग्निं चैव विष्णुं च स्वेन भागधेयेनोपधावति तावेवास्मिन् चक्षुर्धत्तश्चक्षुष्मानेव भवति धेन्वैव एतद्रेतो यदाज्यमनुडुहस्तण्डुला मिथुना देवास्मै चक्षुः प्रजनयति घृते भवति तेजो वै घृतं तेजश्चक्षुः तेजसैवास्मै तेजश्चक्षुरवरुन्ध इन्द्रियं वै। वीर्यं वृङ्क्ते भ्रातृव्यो यजमानो यजमानस्याध्वरकल्पां प्रतिनिर्वपेत् भ्रातृव्ये यजमाने नास्येन्द्रियं वीर्यं वृङ्क्ते पुरा वाचः प्रवदितोर्निर्वपेद्यावत्येव वाक्तामप्रोदिताम् भ्रातृव्यस्य वृङ्क्ते तामस्य वाचं प्रवदन्ति मन्या वाचो न प्रवदन्ति ता इन्द्रियं वीर्यं यजमाने दधत्याज्ञा वैष्णवमष्टाकपालं निर्वपेत् प्रातः सवनस्याकाले सरस्वत्याद्यभाग स्याद्बार्हस्पत्यश्चरुर्यदष्टाकपालो भवत्यष्टाक्षरा गायत्री गायत्रं प्रातः सवनमेव तेनाप्नोति। आज्ञा वैष्णवमेकादशकपालं निर्वपेन् माध्यन्दिनस्य सवनस्याकाले सरस्वत्याद्यभागा स्याद्बार्हस्पत्यश्चरुः यदेकादशकपालो भवत्येकादशाक्षर त्रिष्टुत्रैष्टुभं माध्यन्दिनगं सवनं माध्यन्दिनमेव सवनन्तेनाप्नोत्याज्ञा वैष्णवं द्वादशकपालं निर्वपेत् तृतीयसवनस्याकाले सरस्वत्याज्यभागा स्यात् बार्हस्पत्यश्चरुर्यद्वादशकपालो भवति द्वादशाक्षरा जगति जागतं तृतीयसवनमेव तेनाप्नोति। देवताभिरेव देवताः प्रतिचरति यज्ञेन यज्ञं वाचा वाचं ब्रह्मणा ब्रह्मकपालैरेव छन्दागस्याप्नोति पुरोडाशैः सवनानि मैत्रावरुणमेककपालं निर्वपेत् वशायै काले यैवासौ भ्रातृव्यस्य वशानुबन्ध्यासो एवैषैतस्यैककपालो भवति न हि कपालैः पशुमर्हत्याप्तुम् असावादित्यो न व्यरोचत तस्मै देवाः प्रायश्चित्तिमैच्छन् तस्मा एतगं सोमा रौद्रं चरुं निरवपन्तेनैवास्मिन् रुचमदधुर्यो ब्रह्मवर्चसकामस्यात् तस्मा एतगं सोमा रौद्रं चरुं निर्वपेत् सोमं चैव रुद्रं च स्वेन भागधेयेनोपधावति तावेवास्मिन् ब्रह्मवर्चसन्धत्तो ब्रह्मवर्चस्येव भवति। तिष्यापूर्णमासे निर्वपेत् रुद्रो वै तिष्यः सोमः पूर्णमासः साक्षादेव ब्रह्मवर्चसमवरुन्धे परिश्रिते याजयति। ब्रह्मवर्चसस्य परिगृहीत्यै श्वेतायै श्वेतवत्सायै दुग्धे स्वयं मूर्ते श्वेतायै श्वेतवत्सायै दुग्धं मथितमाज्यं भवति आज्यं प्रोक्षणमाज्येन मार्जयन्ते। यावदेव ब्रह्मवर्चसं तत्सर्वं करोत्यति ब्रह्मवर्चसं क्रियत इत्याहुः। ईश्वरो दुश्चर्मा भवितोरिति मानवीर्चौधाय्ये कुर्याद्यद्वै किञ्च मनुरवदत्तद्भेषजं भेषजमेवास्मै करोति यदि बिभीयात् दुश्चर्मा भविष्यामीति। सोमापौष्णं चरुन्निर्वपेत् सौम्यो वै देवतया पुरुषः पौष्णाः पशवः स्वयैवास्मै देवतया पशुभिः त्वचं करोति न दुश्चर्मा भवति। सोमा रौद्रं चरुन्निर्वपेत् प्रजाकामः सोमो वैरेतोधा अग्निः प्रजानां प्रजनयिता सोम एवास्मै रेतो दधात्यग्निः प्रजां प्रजनयति विन्दते प्रजां। सोमा रौद्रं चरुन्निर्वपेदभिचरन् सौम्यो वै देवतया पुरुष एष रुद्रो यदग्निस्वाया एवैनं देवतायै निष्क्रिय रुद्रायापि दधाति। ताजगार्तिमार्च्छति सोमा रौद्रं चरुन्निर्वपेत् ज्योगामयावि सोमं वा एतस्य रसो गच्छत्यग्निगं शरीरं यस्य ज्योगामयति सोमा देवास्य रसन्निष्क्रीणात्यग्नेः शरीरमुत यदीतासुर्भवति जीवत्येव। सोमा रुद्रयोर्वा एतं ग्रसितकं होता निष्खिदति स ईश्वर आर्तिमार्तोर्नड्वान् होत्रादेयो वह्निर्वा अनड्वान् वह्निर्होता वह्निनैव वह्निमात्मानग्युस्पृणोति। सोमा रौद्रं चरुन्निर्वपेद्यः कामयेत स्वे स्मा आयतने भ्रातृव्यञ्जनयेयमिति वेदिं परिगृह्य अर्धमुद्धन्यादर्धन्नार्धं बर्हिषस्तृणीयादर्धन्नार्धम् इद्भस्याभ्यादध्यादर्धन्न स्व एवास्मा आयतने भ्रातृव्यञ्जनयति। ऐन्द्रमेकादशकपालं निर्वपेन् मारुतगं सप्तकपालं ग्रामकाम इन्द्रं चैव मरुतश्च। सेन भागधेयेनोपधावति त एवास्मै स जातान् प्रयच्छन्ति। ग्राम्येव भवत्याह वनीय ऐन्द्रमधिष्ठयति। गार्हपत्ये मारुतं पापवस्य सस्य विधृत्यै। सप्तकपालो मारुतो भवति सप्तगणा वै मरुतो गणश एवास्मै स जातानवरुन्धे नूच्य। सप्तगणा वै मरुतो गणश एवास्मै स जातानवरुन्धे अनूच्यमान आसादयति। विषमेवास्मा अनुवर्तानं करोत्येतामेव निर्वपेद्यः कामयेत। क्षत्राय च विषेत समदन्दध्यामित्यैन्द्रस्यावद्यन् ब्रूयात्। इन्द्रायानुब्रूहीत्याश्राव्य ब्रूयान् मरुतो यजेति। मारुतस्यावद्यन् ब्रूयान् मरुद्भ्यो नुब्रूहीत्याश्राव्य ब्रूयात्। इन्द्रं यजेति स्व एवैभ्यो भागधेये समदन्दधाति। पितृगृह्णानास्तिष्ठन्त्येतामेव निर्वपेद्यः कामयेत कल्पेरन्निति यथा देवतमवदाय यथा देवतं यजेत्। भागधेये नैवैनान् यथा यथं कल्पयति। कल्पन्त एवैन्द्रमेकादशकपालं निर्वपेद्वैश्वदेवं द्वादशकपालं ग्रामकाम इन्द्रं चैव विश्वागिश्च देवान् स्वेन भागधेयेनोपधावति। त एवास्मै स जातान् प्रयच्छन्ति। ग्राम्येव भवत्यैन्द्रस्यावदाय वैश्वदेवस्यावद्येतथैन्द्रस्य उपरिष्टादिन्द्रियेणैवास्मा उभयतः स जातान् परिगृह्णात्युपाधाय्य पूर्वयं वासो दक्षिणात्। स जातानामुपहित्यै पृष्टियै दुग्धे प्रय्यङ्गवञ्चरुन्नत्पपेन् मरुद्भ्यो ग्रामकामः। पृष्टियै वै पयसो मरुतो जाताः पृष्टियै प्रियङ्गवो मारुताः खलु वै देवतया स जाता मरुत एव स्वेन भागधेयेनोपधावति। त एवास्मै स जातान् प्रयच्छन्ति। ग्राम्येव भवति प्रियवती याज्यानुवाक्ये भवतः प्रियमेवैनकं समानाना अङ्करोति। द्विपदा पुरोनुवाक्या भवति द्विपद एवावरुन्धे। चतुष्पदा याज्या चतुष्पद एव पशूनवरुन्धे। देवासुराः संयत्ता आसन् ते देवा मिथो विप्रिया आसन्ते। एन्योऽन्यस्मै ज्यैष्ठ्यायातिष्ठमानाः। चतुर्धा व्यक्रामन्नग्निर्वसुभिः अग्निर्वसुभिः सोमो रुद्रैरिन्द्रो मरुद्भिः वरुण आदित्यैः स इन्द्रः प्रजापतिमुपाधावत्तमेतया संज्ञान्यायाजयदग्नये वसुमते। पुरोडाशमष्टाकपालं निरवपत् सोमाय रुद्रवते चरुमिन्द्राय मरुत्वते। पुरोडाशमेकादशकपालं वरुणायादित्यवते चरुन्ततो वा इन्द्रं देवाः ज्यैष्ठ्यायाभिसमजानत यः समानैर्मिथो विप्रियः स्यात्। तमेतया संज्ञान्यायाजयेदग्नये वसुमते। पुरोडाशमष्टाकपालं निर्वपेत् सोमाय रुद्रवते चरुमिन्द्राय मरुत्वते। पुरोडाशमेकादशकपालं वरुणायादित्यवते चरुमिन्द्रमेवैनं भूतं ज्यैष्ठ्याय समाना अभिसञ्जानते वसिष्ठः समानाना अम्भ। हिरण्यगर्भ आपो हयत् प्रजापते सवेद पुत्रः पितरगं स मातरगं स सूनुर्भुवत् स भुवत् पुनर्मघः सद्यामौर्णोदन्तरिक्षगं स सुवः स विश्व भुवो अभवत् स आभवत्। उदुत्यञ्चित्रं सप्रत्नवन्नवीयसाग्ने द्युम्नेन संयता बृहत्ततन्थ भानुना निकाव्या वेधसः शश्वतस्कर्हस्ते दधानो नर्या पुरूणि अग्निर्भुवद्रयिपतिरयीनागं सत्राचक्राणो अमृतानि विश्वा हिरण्यपाणिमूतये सवितारमुपह्वये सचेत्ता देवता पदं वाममद्य सवितर्वाममुष्वो दिवे दिवे वाममस्मभ्यगुं सावीः वामस्य हि क्षयस्य देवभूरेरया धिया वामभाजस्याम बडित्था पर्वतानां खिद्रं बिभर्षि पृथिवी प्रया भूमि प्रवत्वति मह्ना जिनोषि महिनी स्तोमासस्त्वा विचारिणि प्रतिष्ठोभन्त्यक्तुभिः प्रयावाजन्नहेशन्तं पेरुमस्यस्यर्जुनि रुदूदरेण सख्या सचेययो मा नरिष्येद्धर्यश्वपीतः। अयं यः सोमोऽन्यथा यस्मै तस्मा इन्द्रं प्रतिरमेम्यच्छ आपान्तमन्युस्त्रिपलप्रभर्माधुनिशिमि वाञ्छरुमागं ऋजीषि सोमो विश्वा आन्यतसावनानि नार्वागिन्द्रं प्रतिमानानि देभुः प्रसुवानः सोमऋतयुश्चिकेतेन्द्राय ब्रह्मजमदग्निरर्चन् वृषायन्तासि शवसस्तुरस्यान्तर्यच्छ गृणते धर्त्रन्दृगंह सबाधस्ते मदञ्च शुष्मयञ्च ब्रह्मणरो ब्रह्मकृतः सपर्यन् अर्को वा यत्तुरते सोमचक्षाः तत्रेदिन्द्रो दधते पृत्सुतुर्याम् वशत्ते विष्णवास आकृणोमि तन्मे जुषस्व शिपिविष्टहव्यं वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः प्रतत्ते अद्य शिपिविष्टनामार्यः शगुंसामि वयुनानि विद्वान् तन्त्वा गृणामि तव समतवीयान् क्षयन्तमस्य रदसः पराके किमित्ते विष्णो परिचक्ष्यं भूत्प्रयद्वभक्ष्ये शिपिविष्टो अस्मि मा वर्पो अस्मदपगूह एतद्यदन्यरूपः समिथे बभूथ अग्ने दादाशुषे रयिं वीरवन्तं परीणसं शिशीहिनः सूनुमतः दानो अग्ने शतिनो दासहस्रिणो दुरो न वा जग्युश्रुत्या अपावृधि प्राचीद्या वा पृथिवी ब्रह्मणा कृधि सुवर्ण शुक्रमुषसो विदिद्युतुः अग्निर्दाद्रविणं पीरपेशा अग्निर्षीयः सहस्रासनोति अग्निर्दिवि हव्यमाततानाग्नेर्धामानि विभृता पुरुत्रा मानो मर्धीरातूभरा घृतन्न पूतं तनूररेपाशुचिहिरण्यं तत्ते रुक्मो न रोचत स्वधावः उभे सुश्चन्द्रसर्पिषो दर्वी श्रीनीश आसनी उतो न उत्पुपूर्या उक्थेषु शवसस्पत इषग्स्तोतृभ्य आभरा वायो शतगं हरीणां युवस्वपोष्याणाम् उत वा ते सहस्रिणो रथ आयातु पाजसा प्रयाभिर्यासि दाश्वागं समच्छा नियुद्भिर्वाय विष्टये दुरोणे निनो रयिगं सुभोजसंयुवे हनिवीरवद्गव्यमश्वियञ्च राधः रेवतीर्नः सधमादेन्द्रे सन्तु तु विवाजाः क्षुमन्तो याभिर्मदेम रेवागिम् इद्रेवतस्तोता स्यात्त्वावतो मघोनः प्रेदुहरिवश्रुतस्य ॐ आदित्येभ्यो भुवद्वद्भ्यश्चरुन्निर्पपेत् भूतिकाम आदित्या वा एतं भूत्यै प्रतिनुदन्ते यो लम्भूत्यै सन्भूतिन्न प्राप्नोत्यादित्यानेव भुवद्वतस्वेन भागधेयेनोपधावति त एवैनं भूतिं गमयन्ति भवत्येवादित्येभ्यो धारयद्वद्भ्यः चरुन्निर्पपेदपरुद्धो वा परुध्यमानो वादित्या वा अपरोद्धार आदित्या अवगमयितार आदित्यानेव धारयद्वतस्वेन भागधेयेनोपधावति त एवैनं विशिदाधृत्य न परुध्यो भवत्यदितेऽनुमन्यस्वेति अपरुध्यमानोऽस्य पदमाददीतेयं वा अदितिर्यमेवास्मै राज्यमनुमन्यते सत्याशीरित्याह सत्यामेवाशिषं कुरुत इह मन इत्याह प्रजा एवास्मै समनसः करोत्युपप्रेतमरुतः सुदानव एना विष्पतिनाभ्यमगुं राजानमित्याह मारुती वै विज्येष्ठो विष्पतिर्विषैवैनगं राष्ट्रेण समर्थयति यः परस्ताद्ग्राम्यवादी स्यात् तस्य गृहात् व्रीहीनाहरेत् शुक्लागश्च कृष्णागश्च विचिनुयाद्ये शुक्लास्युस्तमादित्यं चरुन्निर्पपेदादित्या वै देवतया विद्विषमेवावगच्छति अवगतास्य विडनवगतगं राष्ट्रमित्याहुः ये कृष्णास्युस्तं वारुणं चरुन्निर्पपेत् वारुणं वै राष्ट्रमुभे एव विशञ्च राष्ट्रं चावगच्छति यदि नावगच्छेदिममहमादित्येभ्यो भागं निर्पपामि आमुष्मादमुष्यै विशोऽवगन्तोरिति निर्पपेदादित्या एवैनं भागधेयं प्रेप्सन्तो विषमवगमयन्ति यदि नावगच्छेत्। आश्वत्थान् मयूखान् सप्तमध्यमेषायामुपहन्यात्। इदमहमादित्यान् बध्नाम्यामुष्मादमुष्यै विशोपगन्तोरित्यादित्या एवैनं बद्धवीरा विषमवगमयन्ति। यदि नावगच्छेदेतमेवादित्यं चरुन्निर्वपेदिद्भेऽपि मयूखान् सन्नह्येत्। अनपरुध्यमेवावगच्छत्याश्वत्था भवन्ति। मरुतां वा एतदोजो यदश्वत्थ ओजसैव विषमवगच्छति। सप्त भवन्ति सप्तगणा वै मरुतो गणश एव विषमवगच्छति। देवा वै मृत्योरबिभयुस्ते प्रजापतिमुपाधावन्तेभ्य एतां प्राजापत्यां शतकृष्टलान् निरवपत्तयैवैष्वमृतमदधाद्यो मृत्योर्बिभीयात्। तस्मा एतां प्राजापत्यागं शतकृष्णलान्नर्वपेत्। प्रजापतिमेव स्वेन भागधेयेनोपधावति। स एवास्मिन्नायुर्दधाति सर्वमायुरेति। शतकृष्णला भवति। शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। घृते भवत्यायुर्वै घृतममृतगं हिरण्यम्। आयुश्चैवास्मा अमृतं च समीची दधाति। चत्वारि चत्वारि कृष्णलान्यवद्यति। चतुरवत्तस्याप्त्या एकधा चतुरवत्तस्याप्त्या एकधा ब्रह्मण उपहरत्येकधैव यजमान आयुर्दधात्यसावादित्यो न व्यरोचत। तस्मै देवाः प्रायश्चित्तिमैच्छन्। तस्मा एतगं सौर्यं चरुं निरवपन्तेनैवास्मिन् रुचमदधुः। यो ब्रह्मवर्चसकामः तस्मा एतगं सौर्यं चरुं निर्वपेदमुमेवादित्यं स्वेन भागधेयेनोपधावति। स एवास्मिन् ब्रह्मवर्चसं दधाति। ब्रह्मवर्चस्येव भवति। उभयतो रुक्मौ भवत उभयत एवास्मिन् रुचं दधाति। प्रयाजे प्रयाजे कृष्णलञ्जुहोति। दिग्भ्य एवास्मै ब्रह्मवर्चसमवरुन्धे। आग्नेयमष्टाकपालं निर्वपेत् सावित्रं द्वादशकपालं भूम्यै चरुं यः कामयेत हिरण्यं विन्देय। हिरण्यं मोपनमेदिति यदा आग्नेयो भवत्याग्नेयं वै हिरण्यं। यस्यैव हिरण्यं तेनैवैनद्विन्दते सावित्रो भवति। सवितृप्रसूत एवैनद्विन्दते भूम्यै चरुर्भवति। अस्यामेवैनद्विन्दत उपैनगं हिरण्यं नमति। पिबा एष इन्द्रियेण वीर्येणर्ध्यते। यो हिरण्यं विन्दत एतामेव निर्वपेद्धिरण्यं विद्वानेन्द्रियेण वीर्येण व्यर्ध्यत एतामेव निर्वपेद्यस्य हिरण्यं नश्येत्। यदा आग्नेयो भवत्याग्नेयं वै हिरण्यं। यस्यैव हिरण्यं तेनैवैनद्विन्दति। सावित्रो भवति सवितृप्रसूत एवैनद्विन्दति। भूम्यै चरुर्भवत्यस्यां वा एतन्नश्यति। यन्नश्यत्यस्यामेवैनद्विन्दतीन्द्रः। त्वष्टुः सोममभीषः पिबत्स विश्वं व्यार्चते। स इन्द्रियेण सोमपीठेन व्यार्ध्यत। स यदूर्ध्वमुदवमीत्ते श्यामाका अभवन्। स प्रजापतिमुपाधावत्तस्मा एतगं सोमेन्द्रज्ञश्यामाकं चरुं निरवपत्तेनैवास्मिन्निन्द्रियगं सोमपीठमदधात्। पिबा एष इन्द्रियेण सोमपीठेनर्ध्यते। यः सोमं वमिति यः सोमवामी स्यात् तस्मा एतगं सोमेन्द्रं श्यामाकं चरुं निर्वपेत्। सोमं चैवेन्द्रं च स्वेन भागधेयेनोपधावति। तावेवास्मिन्निन्द्रियगं सोमपीठं धत्तोनेन्द्रियेण सोमपीठेन व्यर्ध्यते। यत्सौम्यो भवति सोमपीठमेवावरुन्धे। यदैन्द्रो भवतीन्द्रियं वै सोमपीठ इन्द्रियमेव सोमपीठमवरुन्धे। श्यामाको भवति। एष वावस सोमः साक्षादेव सोमपीठमवरुन्धेऽग्नये दात्रे। पुरोडाशमष्टाकपालं निर्वपेदिन्द्राय प्रदात्रे। पुरोडाशमेकादशकपालं पशुकामोऽग्निरेवास्मै पशून् प्रजनयति। वृद्धानिन्द्रः प्रयच्छति दधि मधु। घृतमापोधाना भवन्त्येतद्वै पशूनागं रूपगं रूपेणैव पशूनवरुन्धे पञ्चगृहीतं भवति। पाङ्क्ता हि पशवो बहुरूपं भवति, बहुरूपा हि पशवः समृद्ध्यै प्राजापत्यं भवति, प्राजापत्या वै पशवः प्रजापतिरेवास्मै पशून् प्रजनयत्यात्मा वै पुरुषस्य मधु यन्मध्वग्नौ जुहोत्यात्मानमेव तद्यजमानोऽग्नौ प्रदधाति। पङ्क्त्यौ याज्यानुवाक्ये भवतः पाङ्क्तः पुरुषः पाङ्क्ताः पशव आत्मानमेव मृत्योर्निष्क्रिय पशूनवरुन्धे। देवा वै सत्रमासतर्धिपरिमितं यशस्कामास्तेषागुं सोमगुं राजानं यश आर्च्छते। स गिरिमुदैत्तमग्निरनुदैत्तावग्निशोमौ समभवता ताविन्द्रो यज्ञविभ्रष्टोऽनुपरैत्तावब्रवीद्याजयतं मेति। तस्मा एतामिष्टिं निरवपतामाग्नेयमष्टाकपालमैन्द्रमेकादशकपालगं सौम्यं चरुन्तयैवास्मिन् तेज इन्द्रियं ब्रह्मवर्चसमधत्तां यो यज्ञविभ्रष्टः स्यात्। तस्मा एतामिष्टिन्नर्पपेदाग्नेयमष्टाकपालमैन्द्रमेकादशकपालगं सौम्यं चरुं यदा आग्नेयो भवति तेज एवास्मिन् तेन दधाति। यदैन्द्रो भवतीन्द्रियमेवास्मिन् तेन दधाति। यत्सौम्यो ब्रह्मवर्चसन्तेना आग्नेयस्य च सौम्यस्य चैन्द्रे समाश्लेषयेत्। तेजश्चैवास्मिन् ब्रह्मवर्चसं च समीची दधात्यग्निशोमीयमेकादशकपालं निर्वपेद्यं कामो नोपनमेदाग्नेयो वै ब्राह्मणस्य सोमं पिबति स्वामेव देवतागुस्वेन भागधेयेनोपधावति। सैवैनं कामेन समर्थयत्युपैनं कामो नमत्यग्निशोमीयमष्टाकपालं निर्वपेद्ब्रह्मवर्चस कामोऽग्निशोमावेव स्वेन भागधेयेनोपधावति। तावेवास्मिन् ब्रह्मवर्चसन्धत्तो ब्रह्मवर्चस्येव भवति। ఓం శ్రీ పద్మావతీ దేవ్యై నమః. మాతః సమస్త జగతాం మధుకైటభారే వక్షో విహారిణి మనోహర దివ్యమూర్తే శ్రీ స్వామిని శ్రితజన ప్రియదానశీలే శ్రీ వెంకటేశ దయితే తవ సుప్రభాతం అంటూ ప్రతినిత్యము ఆ తల్లిని కీర్తిస్తూ, అమ్మా సర్వలోకాలను కన్న తల్లివైన అలర్మేల్మంగా మధుకైటభులనే రాక్షసులకు శత్రువు అయిన నీవు శ్రీ మహావిష్ణువు యొక్క వక్షస్థలంలో విరాజిల్లుతూ, జనని అమ్మా అతి మనోహరమైన సుందర రూపంతో ప్రకాశిస్తూ ఆశ్రయించిన వారిని అనుగ్రహిస్తూ శ్రీ వెంకటేశదయితే అంటూ శ్రీ వెంకటేశ్వర స్వామి వారికి ప్రియసతివైన శ్రీ మహాలక్ష్మిగా పద్మావతి అమ్మవారిగా మమ్మల్ని అందరినీ అనుగ్రహిస్తూ మాంగళ్య ధారణ చేయించుకున్నటువంటి జగన్మాతగా సుమంగళిగా పెద్ద ముత్తైదువుగా మా అందరినీ అనుగ్రహిస్తున్నావు తల్లి. నాలుగు స్తంభాల నడుమ శిలావేదికపై స్వర్ణ సింహాసనంపై పద్మావతి అమ్మవారు వేంచేపు చేసి అదిగో కనకాంబరపు రంగు పట్టుచీరతో సువాసనలు వెదజల్లే రంగురంగుల పూలదండలతో ఆ తల్లి కంఠసీమను అలంకరించిన ఆ పుష్పాలు, ఆ మాంగళ్యాన్ని చూస్తున్నటువంటి మన భాగ్యం కూడా వర్ణింపనలవిగానిది. ధగధగ మెరుపులీనుతున్నటువంటి ఆ తల్లికి జరిగిన మాంగళ్య ధారణ ఆనంద కర్పూర నీరాజనం సమర్పించారు కైంకర్యార్చకులు. मन्त्रोयोनिं सर्वद्धामानस्य जन्मा अदब्धा सर्भ्राजा मानो हे एव त्रुतो धर्तादाधारत्रीणि आयो धर्माणि प्रथमस्य साधतो वपुंषे पुरूणि धास्ययोनिं प्रथम आविवेशायो वाचमनोदिताञ्चिकेत यस्ते शोकायतन्वं धरे चक्षरद्धिरण्यं सजयो न स्वाहा अत्रा आदधेते अमृता आहृणामास्मे वस्त्राणि विष एरायन्तां प्रेतेते प्रातरं भूर्यङ्गस्तदस्तद आतिष्ठन्त अधुर्यं कविस्तुरस्य मातरा अर्हाणे जाम्ये प्रतिमेरा एथां तदोषुते ए महत्रोधज्मन्नमः कविः काव्ये एनाकृणोमि यत्संयञ्चा अवभियन्ता अवभिक्षामत्रा अमहीरोधा चक्रे वा वृधेते सप्तमर्यादा कवयस्तदक्षस्तासामिदेका आमभ्यं रोगात् आयोर्हस्कम्भ उपामस्य नीडे पथां विसर्गे धरुणे एष तस्थौ उतामृता सर्वता ये मिघण्वन्नसूरात्मा तन्वाहास्तत्सुमद्गोः उत वा शक्रो रत्नं तथा चोर्जया वा यत्स जातेह विर्दाः उत पुत्रपितरं क्षत्रमे ईडे ज्येष्ठं मर्यादामह्वयन् स्वस्तये दर्शन्नता वारुणजास्ते विस्था आवरराजदकृणभोपपुंषी अर्धमर्धेन मया सावृणक्षर्धेनासुष्मवर्धसे अमुरा अविमृधामसिग्मयं सखा आयं वरोणं पुत्रमदित्या इशिरं कविसस्तान्यस्मै वपुंसुवोचामरोदासी सत्यवाचा तदिदा सभवारेषु ज्येष्ठं दितो यज्ञोग्रस्त्वेषणं नः सद्यो यज्ञानो निरेणातिशत्रुर्ण यदे एनं वदन्ति विस्त ऊमाः वावृधानस्य वासाभूर्यो अजाश्चत्रदासायाभेसं दधाति अव्यानच्च व्यनच्च सन्ते एन वन्तप्रभूतामदे एषु त्वेकृतमपि पृञ्चन्ति भूरिद्वर्यते ते त्रिर्भवन्त्यो मा आह स्वादो स्वादीय स्वादुना सृजासमदस्सु मधुमधु नाभियोधीः पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు, భక్తావన దీక్షారత చిద్విలాసుడు, చిద్విలాసుడు, శ్రీనివాస మనోరాజ్య నాయికయగు పద్మ, జ్ఞాన భక్తి భరిత సుగుణ వరమణి గణ సద్మ, శ్రీనివాస మనోరాజ్య నాయికయగు పద్మ, జ్ఞాన భక్తి భరిత సుగుణ వరమణి గణ సద్మ, వరమణి గణ సద్మ. పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు. దాంపత్యము విశ్వానికి శుభకరము, ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము. ఈ ఇరువురి దాంపత్యము విశ్వానికి శుభకరము. ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము, భక్తాళికి హితకరము. పద్మావతి మదిదోచిన శ్రీనివాసుడు, పద్మావతి మదిదోచిన శ్రీనివాసుడు. శీలవతి వేదవతి దాల్చిన మహదవతారం, శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం. శీలవతి వేదవతి దాల్చిన మహదవతారం, శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం.